ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 34 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् चलनशब्दार्थादकर्मकाद्युच् इति विगतपाठे आरब्धस्य सूत्रस्य उदाहरणान्तराणि दृष्टानि। चोपनः, कम्पनः, शब्दनः, रवणः इत्यादीनि। अकर्मकात् इति एतत् पदमादाय दलकृत्यं तत्र उक्तं पठिता विद्यामिति तृण्णन्तेन। ततः अनुदात्ते तश्च हलादेः इति सूत्रं पठितं। नाम अनुदात्तेत यः धातुः हलादिः तस्मात् अकर्मकात् युज् स्यात् इति सूत्रस्य अर्थः दृष्टः। वर्तनः, वर्धनः इति। ततः उक्तम् अनुदात्तेत यः नास्ति, हलादिस्तु अस्ति परन्तु ततः अयं युज् न भवति, तृणेव भवति, अतः भविता इति रूपं तत्र पठितं। तच्छीलादिषु अर्थेषु, नाम सर्वत्रापि अत्र तच्छीलाद्यर्थसम्बन्धः। ततः हलादेः किम्, एधिता, अकर्मकात् किं, वसिता, वस्त्रम् इत्यादीनि अन्यान्यपि उदाहरणानि अत्र दृष्टानि। ततः जुचङ्क्रम्य दन्द्रम्य सृवृद्धिज्वलशुचलशपदपदः इति सूत्रम् अग्रे अस्माभिः पठितं। जुधातुः अत्र सौत्रः भवति। जवनः, चङ्क्रमणः, दन्द्रमणः, सरणः इत्यादीनि उदाहरणानि दृष्टानि। तत्रोक्तं पूर्वेण सिद्धे पदग्रहणं लशपदपद इति उकया बाधा मा भूत् इति। तेन ताच्छीलिकेषु परस्परं वासुरुविधर्नास्ति, तेन अलङ्करीयस्तृन्न इत्युक्तम्। ततः क्रुधमण्डार्थेभ्यश्च इति अग्रे सूत्रं पठितं। नाम क्रुधमण्डार्थेभ्यः धातुभ्यः युज् स्यात् इति अर्थः पठितः। क्रोधनः, रोषणः, मण्डनः, भूषणः इत्यादीनि उदाहरणानि साधितानि। ततः नयः इति अग्रिमं सूत्रं पठितं। यकारान्तात् युज् न स्यात्, क्नूयिता, क्ष्मायिता तृन्नेव भवति इत्युक्तम्। पुनः युज् निषेधविधायकम् इतोपि अग्रे सूत्रं पठितं। सूददीपदीक्षश्च युज् न स्यात् इत्युक्तम्। सूदिता, दीपिता, दीक्षिता इत्यादीनि उदाहरणानि साधितानि। ततः उक्तं नमिकम्पि स्म नमिकम्पि स्म जसकमहिंसदीपोर्रः इति रेण युचो बाधे सिद्धे दीपेर्ग्रहणं ज्ञापयति ताच्छीलिकेषु वासुरुविधृनास्ति इति प्रायिकं, नाम तत् प्रायिकमस्ति। तेन कम्रा, कमना, कम्प्रा, कम्पना इत्यादयः प्रयोगाः सिद्ध्यन्ति। ततः तत्र यदि सूदेर्युज्न कथं मधुसूदनः इति तत्र अयमपि प्रयोगः। नन्द्यादित्वात् तत्र ल्युना साधिता। नन्दिगृहीपचादिभ्यो ल्युणिन्यचः इति भावः। ततः उकै प्रत्ययविधायकं सूत्रं पठितं। लशपदपदस्था भूवृषहनगमश्रुभ्य उकै इति। लाशुकः, पातुकः इत्यादीनि रूपाणि अत्र सर्वाणि अपि दृष्टानि।
ततः शाकन् प्रत्ययः पठितः। जल्पभिक्षकुट्टलुण्टवृणशाकन्। जल्पाकः भिक्षाकः कुट्टाकः लुण्टाकः वराकः वराकी। षित्करणं स्त्रियां नीषर्थम् इति उक्तम्। ततः प्रजोरिनिः इति सूत्रं पठितं। प्रजवी प्रजविनौ प्रजविनः नाम इनि भवति इति। इनि प्रत्ययविधायकं सूत्रान्तरं पठितं। जीदृक्षिविश्रीण्वमाव्यथाव्यमपरिभुवृजुभ्यश्च। अत्र क्रमशः जयि दरी क्षयि विश्रयि अत्ययि वमि अव्यथि अभ्यमी परिभवी प्रसवी इत्यादीनि उदाहरणानि दृष्टानि। ततः स्पृहि गृहि पतिदै निद्रातन्द्रा श्रद्धाभ्य आलुच इति अग्रिमं सूत्रं पठितम्। आलुच् प्रत्ययविधायकम्। अत्रोक्तम् आद्यास्त्रयश्चुरादौ अदन्ताः नाम स्पृह्यादिषु। अतः प्रकृते स्पृहयालुः गृहयालुः पतयालुः दयालुः निद्रालुः एतानि रूपाणि साधितानि आलुजन्तानि। तन्द्रालुः इत्यत्र तु विशेषः उक्तः। तत्पूर्वको द्रा तदो नान्तत्वं निपात्यते। तन्द्रालुः श्रद्धालुः इति। तद् शीङो वाच्यः शयालुः इति वार्तिकं पठितं। नाम शीङ् धातोः आलुजु वक्तव्यः इति। अतः मूले एतावान् मूलभागः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। स्पृहि गृहि पतिदै निद्रा तन्द्रा श्रद्धा एभ्यः सप्तभ्यः आलुच् स्यात् तच्छीलादिष्वित्यर्थः। स्पृहयालुरिति स्पृहधातोरदन्तादालुच् अयामन्त इति णेरय निलोपापवादः अल्लोपस्य स्थानिवत्वान्न लघुपदगुणः। एवं गृहयालुः पतयालुरित्यत्र च अल्लोपस्य स्थानिवत्वान्नोपदः वृद्धिः। निद्रालुरिति द्राकुत्सायां गतौ निद्रा निपूर्वादालुच् तत्पूर्वोद्रेति। तच्छब्दपूर्वोद्रा धातु तन्द्रेत्यनेन गृह्यतेत्यर्थः। श्रद्धालुरिति श्रदित्यव्ययं तत्पूर्वात् धातोरालुच् शीङो वाच्य इति आलुजिति शेषः इति। एतावत् पर्यन्तः व्याख्याभागश्च अस्माभिः गते पाठे पठितः। अयं 34 पाठः पूर्वकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् पूर्वकृदन्तप्रकरणस्यास्य 35 पाठः अस्माकं क्रमे आरब्धो भवति। समीचीनम्। अतः इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। दाधेट् मूलं पश्यामश्चेत् तत्र दाधेट् सिषदसदोरुः इति दृश्यते सूत्रम्। सूत्रे द्वे पदे स्तः। दाधेट् सिषदसदः इति एकं पदं पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनान्तं। रुः इति प्रथमान्तं विधीयमानं। व्याख्याता कथयति दाधेट् सि षद् सद् येषां द्वन्द्वात् पञ्चमी। सम्यक्। एते धातवः पूर्वं पठिताः वर्तन्ते एव। कथयति एभ्यः रुप्रत्ययः स्यात् तच्छीलादिष्वित्यर्थः। समीचीनम्। तत्र सूत्रार्थः उक्तः। मूले उदाहरणानि द्रष्टव्यानि। दारुः धारुः सेरुः शद्रुः सद्रुः। तर्हि प्रकृते डुदायदाने इति वा दो अवखण्डने इति वा दो अवखण्डने इति चेत् तस्य आदेश उपदेशे इत्यनेन आत्वं भविष्यति।
अतः दारूपात् धातोः रुप्रत्यये दारु दारु शब्दः अत्र पुल्लिङ्गे व्यवहृतः अस्ति, नपुंसकलिङ्गे अपि श्रूयते दारु काष्ठादिषु अर्थेषु काष्ठार्थे प्रसिद्धः एवं खलु। एवं काष्ठार्थे प्रायः नपुंसकलिङ्गे एव अस्ति। अत्र तु अर्थान्तरं दारुः इत्यत्र पुल्लिङ्गे ग्राह्यम्। ततः धारुः धेटपानेति धातोः आत्वं विधाय आदे च उपदेशेषिति दाधेटसिषदोरुः इत्यनेन रुप्रत्यये सति धारु धार् इति उकारान्तपुल्लिङ्गशब्दः सिद्धः भवति। दाधेट् अग्रे अस्ति सि षियबन्धने धात्वादेशः सः सि रु धातोः गुणः सेरु सम्यक् बन्धनं कर्तुं यस्य स्वभावः शीलं सः सेरुः। ततः शद् धातुः शद्लुशातने शद् धातोः रु शद्रु शद्रुः इति सिद्ध्यति। ततः सद् धातुः शद्लु विशरणगत्यवसादनेषु इति धातुः पठितः खलु, ततः रुप्रत्यये सद्रुः इति रूपं सिद्धं भवति। एतावानेव विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रे अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति सृघस्यदः मूले पश्यामश्चेत् सृघस्यदः मर्च् इति दृश्यते सूत्रम्। तत्र सृघस्य दः इति पञ्चम्यन्तं प्रथमं पदं भवति, क्मर्च इति विधीयमानं प्रथमान्तम्। व्याख्याता कथयति सृघसि अद् एषां द्वन्द्वात् पञ्चमी। तच्छीलादयः अर्थाः अनुवर्तन्ते, धातोः प्रत्ययः परश्च अयञ्च आधिकारः वर्तते एवं खलु। अग्रे घसिः प्रकृत्यन्तरं सृघसि अद् एषाम् इति प्रकृत्यन्तरम् इति कथयन् अस्ति एवं खलु। कः अभिप्रायः? आमामां, नाम घ इति नावगच्छन्तु भवन्तः, सृघस्यद् एवं रीत्या मावगच्छन्तु, सृघसि अद् एवं रीत्या तत्र सम्यक्तया विच्छेदम् अवगच्छन्तु इति भावः। तत्र घस्ल् अदने इत्यपि धातुः एकः पठितः खलु अस्माभिः। यद्यपि तत्र आदभक्षणे इत्यपि भवति, परन्तु भौवादिकः घस्लु अदने इत्यपि धातुः एकः वर्तते। नाम अदस्थाने घस्लादेशः अपि पठितः खलु अस्माभिः, सः न, अत्र तु घस्ल् इति धातुः ग्राह्यः इति चिन्तयामः। व्याख्यातुः एतत् विवरणेन, नाम घसिः प्रवृत्त्यन्तरम् अस्तु। तर्हि तत्र रूपाणि पश्यामः। प्रत्ययः कः? क्मर्च। तस्य किमवशिष्यते? मर। सृमरः एवं खलु। सृगतौ इति धातोः सृघस्यतः क्मर्च सृमरः नाम गमनशीलः। एवमेव घस् धातोः क्मर्च घस्मरः खादनस्वभावयुक्तः। ततः सृघस्य अद् इति अद्मरः, इदमपि खादनस्वभावयुक्तः जनः तस्य कृते एवं खलु। घस्ल् अद् अनयोः द्वयोः धातोः समानः एव अर्थः। सम्यक्। इति अयं विशेषः क्मर्च सम्बद्धः भवति। इदानीम् अग्रिमं सूत्रं पठामः।
भञ्जभासा व्याख्याता इङ्गितं करोति। मूल्यं पश्यामश्चेत् भञ्जभासमिदो घुरुचु इति अस्ति। तत्र भञ्जभासमिदः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। घुरुचु इति प्रथमान्तं विधीयमानं भवति। एवं खलु तच्छीलादयः अर्थाः अनुवर्तन्ते, धात्वादयः अधिकाराः च सम्बध्यन्ते, धातोः प्रत्ययः परश्च इत्यर्थः। व्याख्याता कथयति भञ्जभासमिद् येषां द्वन्द्वात् पञ्चमी। एवं किल। अर्थं कथयति येभ्यः घुरुच स्यात् तच्छीलादिष्वर्थेषु, तच्छीलादिषु इत्यर्थः। घचाविधौ नाम घुरुचि, घकारः चकारः च इति संज्ञकः भवति, उद् इति अवशिष्यते। भङ्गुरः इति उदाह्रियते भजधातोः। एवं खलु प्रकृते भञ्जो आमर्दने इति धातुः नोपदः। सम्यक्। भञ्ज उर, भज धातु न भञ्ज धातु, भञ्ज उर कथयति व्याख्याता चजोः कुगणितो इति कुत्वं भङ्ग उर, नकारस्य अनुस्वारः परसरणत्वेन नकारः लभ्यते। भङ्ग उर, भङ्गुर। एवं खलु। भासुरः, भञ्ज भास, भास इत्यस्ति खलु अग्रे। भासुर्दीप्तौ इति धातुः पठितः। घुरुचि भासुरः इति रूपं सिद्धं भवति। मेदुरः, मिद् अर्थात् इमिदा स्नेहनमोचनयोः इति धातुः। मिद् उर लघुपदगुणः, मेदुरः इति इदम् अत्र उदाहरणं भवति। ततः अग्रिमं सूत्रमधुना पठ्यते। व्याख्याता कथयति विधिभिधि। मूले पश्यामः चेत् विधिभिधिच्छितेः कुरुच, अत्र लघुपदगुणः नापेक्षितः इति कृत्वा कित्करणं कृतं कुरुच इति। व्याख्याता कथयति तच्छीलादिष्वेव इत्यर्थः। विधिभिधिच्छिदेः अत्र समाहारः भवति, विधिश्च भिदिश्च छिदिश्च, तथापि पुंस्त्वम् अस्ति, तस्य सौत्रत्वात् अङ्गीकारः कर्तव्यः। ततः व्याख्याता कथयति विधेर्ज्ञानार्थस्यैव ग्रहणं न तु लाभार्थस्य, कुतः व्याख्यानादित्याहुः। विदुर इत्यादौ कित्वात् लघुपदगुणः, कित्वान् न लघुपदगुणः एवं। तर्हि ज्ञानार्थकस्य एव ग्रहणम् अस्ति विद इत्येतस्य इत्युक्तं खलु। एवं खलु। तर्हि विदधातोः कुरुचि, विदुरः, कुरचः उर इति अवशिष्यते अतः। सम्यक्। भिद् धातोः उरुचि भिदुरः। ततः छिद् धातोः छिदिर्, विदज्ञाने भिदिर्विदारणे अधुना छिदिर्द्वैधीकरणे, अतः कुरुचि छिदुरः, छिदुरम् इति नपुंसकलिङ्गे उदाहृतं वर्तते। भिदुरम् इत्यपि नपुंसकलिङ्गे एव उदाहृतमस्ति। विशेष्यं यस्मिन् वचने यस्मिन् लिङ्गे अस्ति तल्लिङ्गानुसारम् एतदन्तानां नाम कुर्जन्तानामपि लिङ्गनिर्णयः कर्तुं शक्यते। अस्तु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः।
व्याख्याता कथयति इण्णशिजि मूलं पश्यामश्चेत् इण्णशिजि सर्तिभ्यः क्वरप् इति सूत्रं दृश्यते। तत्र इण्णशिजि सर्तिभ्यः इति पञ्चम्यन्तं क्वरप् इति प्रथमान्तं भवति। व्याख्याता कथयति इण्णशिजि सृ एभ्यः क्वरप् स्यात् तच्छीलादिषु इत्यर्थः। तच्छीलादयः अर्थाः अनुवर्तन्ते, धात्वादयः अधिकाराश्च। तत्र एतेषाम् इतरेतरयोगद्वन्द्वः च वर्तते। केषाम्? इण् नशि जि अपि च सर्ति। सर्ति नाम सृधातुः, तस्य ष्टिपा निर्देशः कृतः वर्तते। कथयति कित्वान् गुणः पित्वं तु तुगर्थं, नाम तुग् भवतु तदर्थं पित्वं क्वरपः विहितम्। इण् धातोः क्वरपि एवं खलु। इत्वरः कथम्? इण् वर, ततः ह्रस्वस्य पिति कृति तुक् इत्यनेन तुकि इत्वरः इति सिद्ध्यति। टिड्ढाणै द्वये सजदग्नः ठक् टै कै क्वरपः इति पठितं खलु। टिड्ढाणै द्वये सजदग्नः मात्रच्च तय्यप् ठक् टै कै क्वरपः। अतः क्वरबन्तात् नाम क्वरबन्तात् अत्र स्त्रीत्वविवक्षायां ङीपिति भावः। अतः इत्वरी एवं खलु। नशि इत्वरः इत्यत्र तु इण् धातुः गत्यर्थकः। नशि इत्यत्र णश अदर्शने नश् इति अवशिष्यते। क्वरपि नश्वर इति लभ्यते। स्त्रियां नश्वरी इति वक्तुं शक्यते अत्रापि। जि धातुः जये जयार्थकः। क्वरपि तुगागमः भवति जित्वरः, जित्वरी इति स्त्रियामपि वक्तुं शक्यते। सृगतौ क्वरपि तुकि च सृत्वर विभक्तिकार्ये सित्वरः पक्षे नाम स्त्रियां सित्वरी। इमानि अत्रोदाहरणानि भवन्ति। अग्रे सूत्रं वर्तते गत्वरश्च। तत्र गत्वरः इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। तत्र निपातनम् इदं वर्तते। व्याख्याता कथयति गमेरिति मूले पश्यन्तु। गमेः अनुनासिकलोपोऽपि निपात्यते। गम् धातोः तत्र नाम गमेः क्वरप् प्रत्ययः। व्याख्यातारं पश्यन्तु। गमेः क्वरप् अनुनासिकलोपस्य निपात्यते इत्यर्थः। एवं खलु। कथयति झलादिप्रत्ययपरकत्वाभावात् अनुनासिकलोपस्य अप्राप्तिः अतः कृत्वा इदमारब्धम्। एवं खलु। अनितां हलुपदहायाः ङीति किमुक्तं? झलादिप्रत्ययपरकत्वाभावः। झलादिप्रत्ययपरकत्वं नास्ति, यतः वर क्वरपः वर इति अवशिष्यते खलु। वकारः झल् प्रत्याहारेणान्तर्भवति खलु। अतः सूत्रेण न प्राप्तिः भवति, निपातितं। पित्वा तुक् एवं खलु। क्वरप् पित् भवति खलु। अतः अनुनासिकलोपानन्तरं ह्रस्वस्य पितिकृतितुक् इत्यनेन तुकि सति गत्वरः इति सिद्ध्यति। स्त्रियां तु गत्वरी। व्याख्याता कथयति टिड्ढ इति ङीप्। एतेन ङीप् इति प्रत्ययः भवति इति भावः। समीचीनम्। इति गत्वरश्च इति सूत्रगतः विशेषो भवति। सम्यक्।
इदानीम् अग्रिमं सूत्रं पश्यामः। तत्र मूले व्याख्यायां च सूत्रं दृश्यते, जागरूकः इति। तत्र जागुः इति पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तं भवति। ऊकः इति प्रथमान्तं भवति। व्याख्याता कथयति जागृत्यस्य जागुरिति पञ्चम्यन्तं पदं। सम्यक्। अतः तत्र जागृनिद्राक्षये इति धातुः अस्माभिः स्मर्तव्यः, यः पूर्वं पठितः वर्तते। सम्यक्। तदाह जागर्तेरिति नाम तच्छीलादयः अर्थाः न वर्तन्ते, धात्वादयः अधिकाराश्च। मूले पश्यामः। जागर्ते रूकः स्यात्, तच्छीलादिष्वित्येव व्याख्याता कथयति। किमुदाह्रियते? जागरूकः कथयति ऋकारस्य गुणः परत्वं, परत्वं न रपरत्वम् इति वक्तव्यं। रे र इति लुप्तः वर्तते, तदा योजनीयः। अतः प्रकृते अपि च अयं धातुः ऋकारान्तः न तु ऋदित् इति पूर्वं पठितमस्ति बहुत्र। सम्यक्। अतः जागृ ऊक गुणः जागर ऊक जागरूक विभक्तिकार्ये जागरूकः इति व्याख्याता कथयति। सिद्धरूपं तु न निपातितम्। उत्तरसूत्रे ऊकः इत्यनुवृत्तिप्रसङ्गात्। सम्यक्। गत्वरश्च इतिवत् जागरूकश्च इति न निपातितं, यतः अग्रे अग्रिमसूत्रे ऊकप्रत्ययः अपेक्षितः, तस्य अनुवर्तनम् अपेक्षितम् इति कृत्वा। अस्तु। अग्रिमं सूत्रं वर्तते मूले व्याख्यायां च, यजजपदशाञ्यङः इति। तत्र यजजपदशाम् इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः बहुवचनान्तं भवति। यङः इति पञ्चम्यन्तं भवति। इतरेतरयोगद्वन्द्वः भवति यजजपदशाम् इत्यत्र। व्याख्याता कथयति यजजपदश एषां त्रयाणां द्वन्द्वः, पञ्चम्यर्थे षष्ठी, तदाह एभ्य इति मूले। एभ्यः ञङन्तेभ्यः ऊकः स्यात् तच्छीलादिष्वित्येव इति कथयति। सम्यक्। व्याख्याता कथयति ननु दंशेर्नोपधत्वात् कथं दशामिति निर्देशः इत्यतः भाविनेति मूले द्रष्टव्यम्। दशामिति भाविना नलोपेन निर्देशः, नाम यः नलोपः अत्र भविष्यति तन्नलोपविधानपुरस्सरम् अत्र निर्देशः कृतः वर्तते इति भावः। कथयति ऊके कृते सति भविष्यतः नलोपस्य अत्र निर्देशः इति यावत्। अस्तु। तत्र उदाह्रियते यायजूका। सम्यक्। अपि च ञङः इत्यपि उक्तं खलु। ञङः इति पञ्चम्यन्तं वर्तते, नाम धातोरेकाचो हलादेः क्रियासमव्यवहारे यङ् इति यङन्तप्रकरणे यः यङ् पठितः सः अपि स्मर्तव्यः अत्र। अतः शुद्धेभ्यः एभ्यः धातुभ्यः ऊक इति न, परन्तु यङन्तेभ्य एव अत्र ऊकप्रत्ययः वर्तते इति भावः। सम्यक्। यायजूक इति। तर्हि प्रकृते यज धातोः यङन्तः प्रयोगः भवति यायज्य, तस्मात् ऊकप्रत्ययः। कथयति व्याख्याता यस्य हलः इति यलोपः अतो लोपः
अकारस्यापि लोपः भवति। किम् अवशिष्टं? या यज् ऊक, या यज् ऊक व्याख्याता कथयति दीर्घोकितः इति अभ्यासस्य दीर्घः, तत्तु भवत्येव यङन्तप्रक्रियायाम्। एवं खलु। यायजूकः धातुः कः? यज इति धातुः। सम्यक्। नाम पुनः पुनः अतिशयेन वा यजते एतादृशशीलं स्वभावः, तद्धर्मः, तत्साधुकारी इत्यादयः अर्थाः यदि स्वीक्रियन्ते तदा यायजूकः इति शब्दः सिद्धः भवति। ततः जञ्जपूकः एवं खलु, तत्र जपधातुः भवति। जञ्जप्य इति यङन्तः धातुः अस्माभिः पूर्वं पठितः। व्याख्याता जप जभ दः दश भञ्जपशाञ्च इति अभ्यासस्य तत्सर्वं पूर्वं पठितं वर्तते। जञ्जप्यधातोः ऊके प्रत्यये सति जञ्जपूकः। सम्यक्। बहु अथवा अतिशयेन अथवा पुनः पुनः तत्र जपनस्वभावः यस्य सः। ततः एवं दन्दशूकः इति। एवं खलु। यतः अन्तिमः धातुः दंशधातुः वर्तते खलु, अतः तत्र दन्दशूकः। तर्हि अत्र दन्दश्य इति यङन्तः भवति प्रयोगः। तत्र नलोपः गतः भवति। अभ्यासे तु नुग्भूतः नकारः श्रूयते। सम्यक्। अतः दन्दश्य ऊक यलोपः दन्तशूक। एवं खलु। पुनः पुनः अथवा अतिशयेन यः दशनं करोति सः दन्दशूकः, सर्पादिः अथवा वृश्चिकादिः, कर्कटादिर्वा अथवा कश्चन दुर्जनो वा, दन्दशूकः। समीचीनम्। इति ऊकप्रत्ययविधिः। अस्तु, अग्रे इदानीम् अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति नमिकम्पि। मूले पश्यामश्चेत् नमिकम्पिस्म्यजसकमहिंसदीपोरः इति अस्ति सूत्रम्। तत्र नमिकम्पिस्म्यजसकमहिंसदीपः इति पञ्चमी विभक्तेः एकवचनं समाहारद्वन्द्वः च अत्र भवति। व्याख्याता कथयन्नस्ति नमिकम्पि स्मि अजस् कम हिंस कम हिंस दीप येषां द्वन्द्वात् पञ्चमी एकवचनं। सम्यक्। रः इति तु प्रथमान्तं। तच्छीलादयः अर्थाः अनुवर्तन्ते, धात्वादयः च अधिकाराः सम्बध्यन्ते। सूत्रार्थः व्याख्यात्रा उच्यमानः वर्तते। एभ्यः सप्तभ्यः रप्रत्ययः स्यात् तच्छीलादिषु इत्यर्थः। अजस् धातोः धातुपाठे अदर्शनात् जसिर्नयपूर्व इति मूले उक्तं खलु। अस्तु, ततः पूर्वं विद्यमानानि उदाहरणानि अपि साधयामः। अथ उदाहरणानि क्रमशः एव द्रक्ष्यामः। व्याख्याता यद् कथयन्नस्ति पश्यामः। कथयति जसिर्नयपूर्व इति। जसुमोक्षणे अयं नयपूर्वः शक्तिस्वभावात् क्रियासातत्येव वर्तते इत्यर्थः। निपातनात् धातुना नयः समासे नलोपो नयः इति नयः इति नलोपः। सम्यक्। अस्तु, तर्हि अत्रोदाह्रियते। एकैकं धातुं स्वीकुर्मः। प्रथमः धातुः नम्, अर्थात् णमु प्रह्वत्वे शब्दे इति धातुः पठितः खलु। सः र इति प्रत्ययः भवति। प्रत्ययः रकाराकार सङ्घातरूपः शब्दः भवति। एवं खलु। नाम रेफः एव नास्ति अत्र, अकारोऽपि वर्तते इति भावः। अतः
नम्र विभक्तिकार्ये नम्रः इति सिद्ध्यति। कपि चलने इति त्वान्नं भवति, अनुस्वारः परसवर्णादिकं कृत्वा कम्प् र कम्प्रः कम्पनस्वभावयुक्तः। अग्रे तत्र धातुः पठितः स्मि। श्मिङ् ईषद्धसने खलु, आम्, तर्हि स्मि र गुणः सार्वधातुकारधातुकः स्मेरः। ततः अजस् इत्युक्तं खलु, रप्रत्यये सति अजस्र अजस्रं सन्ततमित्यर्थः। तत्र सिद्धान्तः पठितः एव अस्माभिः, नाम नञ्पूर्वकात् जस् धातोः इदं भवति। नया जसः जस् धातुना नयः समासः अत्र निपात्यते। सन्ततमित्यर्थः इति उक्तं मूले, नाम निरन्तरमिति भावः। ततः अग्रे धातुः वर्तते कम। तत्र कमुकान्तौ इति रप्रत्यये कम्रः इति, पूर्वं कम्रा कन्या इति पठितं खलु, कम्रा युवतिः, इच्छाशीला इति अर्थः। अस्तु, ततः हिंस्रः इति वर्तते। अत्र हिसि हिंसायां नुमागमः भवति। रप्रत्यये हिंस्रः हिंसनशीलः हिंसाशीलो वा। ततः दिपि दीप्तौ अन्तिमः धातुः अस्ति खलु, दीप् इति। दीप्रः प्रकाशनशीलः अथवा दीप्तिशीलः इति इमानि अत्र उदाहरणानि भवन्ति। इदानीम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति, व्याख्याता कथयति सनाशंस, मूले पश्यामश्चेत् सनाशंसभिक्ष उः इत्यस्ति। तत्र सनाशंसभिक्षः इति पञ्चमी भवति, पञ्चमी विभक्तेः एकवचनान्तम्। उः इति प्रथमान्तं भवति। तच्छीलादयः अर्थाः वर्तन्ते, धात्वादयः च अधिकाराः। तत्र सञ्च आशंसश्च भिक्ष च येषां समाहारः भवति। व्याख्याता कथयन्नेव अस्ति, सन् आशंस भिक्ष येषां त्रयाणां द्वन्द्वात् पञ्चमी एकवचनं। सनिति सन्प्रत्ययान्तं गृह्यते इत्युक्तम्। सम्यक्। षणुदाने षणसम्भक्तौ इत्यनयोः सुनग्रहणम्। गर्गादिषु विजिगीषु शब्दपाठः लिङ्गात्। गर्गादिगणे विजिगीषु इति पठितः, तत् कथं सिद्ध्येत्? सन्नन्तात् उप्रत्ययः यदि उच्येत तदा एव सिद्ध्येत्। तद् केन वक्तव्यं? तद् प्रकृतसूत्रेणैव वक्तव्यम्। अतः षणादिधातुः अत्र नास्ति इति भावः। अग्रे एभ्यः उप्रत्ययः स्यात् तच्छीलादिषु इत्यर्थः इति सूत्रस्य अर्थः अवगन्तव्यः। तत्र उदाह्रियते किं? चिकीर्षुः टुक्रियकरणे धातुः भवति, कृधातोः सन्प्रत्ययः भवति। सम्यक्। तत्र सनि इत्थं भवति धातोः नैव आदौ तत्र एवम् इत्थं भवति खलु, किर् सु रप्रसन् किर्किरसु किकिरसु चिकिरसु दीर्घः चिकीरसु हलिचित्यादिकं प्रायः चिकीर् क्षन्तव्यं चिकीर् स चिकीर्ष सन्नन्तप्रक्रिया स्मर्तव्या तावदेव। तत्सन्नन्तप्रकरणे अस्माभिः विस्तरेण पठितमस्ति। चिकीर्ष षत्वं चिकीर्ष इति सिद्ध्यति हला आदेशप्रत्ययोः इति, एवं खलु। इदानीम् अस्मात् सन्नन्तात् सनाशंसभिक्ष उः इत्यनेन उप्रत्ययः चिकीर्ष उ
समीचीनं। ततः अतोलोपः इत्यनेन अकारलोपः चिकीर्ष उ चिकीर्षु विभक्तिकार्ये कृते चिकीर्षुः चिकीर्षु चिकीर्ष चिकीर्षु चिकीर्षवः इत्यादीनि रूपाणि ओकारान्तवत् भवन्ति। सम्यक्। व्याख्यात्रा अस्मिन् विषये किमपि नोक्तं। सः आशंसुः इत्यत्र कथयन्नस्ति। कथयति आङ्ः शसि इच्छायाम् इत्यस्मादाहुः। आङ्ः शसि इच्छायां तत्र आङ्पूर्वकतया तत् प्रयुज्यते। अत्र उप्रत्ययः भवति आशंसुः। एवं खलु नाम आशंसाशीलः चिकीर्षुः चिकीर्षाशीलः। भिक्ष भिक्ष भिक्षायाम् इति धातुः खलु। अतः भिक्षाशीलः भिक्षायाचनादिशीलः भिक्षुः इति रूपं सिद्ध्यति इति अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं पठ्यते। विन्दुरिच्छुः विन्दुः इच्छुः एवं खलु। विन्दुः इति प्रथमान्तं प्रथमविभक्ते एकवचने इच्छुः इति प्रथमान्तं। मूले उच्यते वेतेर्नुम् इषेर्च्छत्वं च निपात्यते। ताच्छीलादितिः अर्थः अत्र सम्बध्यते। वेत्तेर्नुम् व्याख्याते विदज्ञाने इत्यस्मात् उप्रत्यये प्रकृतेर्नुमागमः इषु इच्छायाम् इत्यस्मात् उप्रत्यये षकारस्य छत्वं च निपात्यते इत्यर्थः। वेत्ति इति मूले वेत्ति तच्छीलो बिन्दुः व्याख्याते धातुप्रदर्शनं तच्छील इति वेदनशील इत्यर्थः। इच्छति इति इच्छुच्छा इषु इच्छायाम् इति धातुप्रदर्शनम् इच्छुरिति एषणशील इत्यर्थः। अतः एतत् शब्दद्वयं बिन्दुः ज्ञानशीलः इच्छाशीलः इच्छुः एवम् अत्र रूपद्वयमिदम् उप्रत्ययान्तं निपात्यते। सम्यक्। इदानीमग्रे अग्रिमं सूत्रं पठनीयं। मूले व्याख्यायां च सूत्रं दृश्यते क्याच्छन्दसि इति। क्यात् इति पञ्चम्यन्तं भवति, छन्दसि इति सप्तम्यन्तं भवति। समीचीनं। तच्छीलादयः अर्थाः धात्वादयः च अधिकाराः सम्बध्यन्ते। व्याख्याता कथयति क्यप्रत्ययान्तात् उप्रत्ययः स्यात् तच्छीलादिषु छन्दसि इत्यर्थः। एवं खलु। तत्र उदाहरणमपि प्रदत्तं वर्तते मूले। किं देवान् जिगाति सुम्नयुः इति। सुम्नयुः तत्र मम पुस्तके ईषत् पाठः भ्रष्टः वर्तते। सः पाठः सम्यक् कर्तव्यः। सुम्नयुः। समीचीनम्। अस्तु। तर्हि प्रकृते किं नाम तत्र किमुक्तं व्याख्यात्र क्यप्रत्ययान्तात् उप्रत्ययः स्यात्। तर्हि प्रकृते आत्मनः सुम्नम् इच्छति एवं खलु इति विवक्षायां स्वात्मनः क्यचित्तेन क्यचित् प्रत्ययः भवति। क्यजन्तः सुम्नय इति शब्दः अत्र सिद्धः भवति। सम्यक्। तत्र छन्दस्य पुत्रस्य इति अग्रे पठिष्यते। क्यचिच इति ईत्वस्य निषेधः क्रियते। सुम्नय क्यजन्तं लब्धम्। इदानीं क्यात् छन्दति इत्यनेन उप्रत्ययः सुम्नय उ। अतोलोपः इत्यनेन अकारस्य लोपे सति सुम्नयु। तत्र सुम्न एवं सुम्नय इत्यत्र यकारोत्तरवर्तिनः अकारस्य लोपः क्रियते। सुम्नय् उ सुम्नयु विभक्तिकार्ये सुम्नयः इति रूपं सिद्धं भवति। तद्व्याख्यात्र सर्वापि प्रक्रिया उक्ता अस्ति। पश्यन्तु। सुम्नं सुखं। सुम्नं नाम सुखं। तदात्मनः इच्छति इत्यर्थः। सुम्नशब्दात् क्यच्
न छन्दस्य पुत्रस्य निषेधात् क्यचि च इति इत्थम् अकृसार्वधातुकयोः सार्वधातुकयोर्दीर्घति दीर्घश्च न सुम्नय इति व्यजन्तात् उप्रत्ययः आतो लोपः न अतो लोपः। सम्यक्। अस्तु, तर्हि प्रकृते इदं सूत्रं किमर्थं पठितम् इति चिन्तनस्य विषयः अस्ति। नाम छान्दसः खलु विषयः, तदर्थं तु भवता भिन्नमेव प्रकरणं कृतमस्ति दीक्षितेन। अतः तत्रैव खलु सूत्रमिदं पठितुं शक्यते। अत्र मध्ये आगत्य कुतः इदं सूत्रम् उपात्तं, बालमनोरमाकारेण तु एतावता किमपि नोक्तम्, अग्रे कदाचित् उच्येत, पश्यामः। भवतु, अग्रिमं सूत्रमिदानीं पठामः। तत्र व्याख्याता इङ्गितं करोति आदृगम। मूले पश्यामश्चेत् आदृगमः न जनः किकिनौ लिट् च, अयमपि छन्दसः विषयः। अस्तु, तत्र आदृगमः न जनः इति समाहारः भवति। किकिनौ इति प्रथमाविभक्तेः द्विवचनं, लिट् इति प्रथमान्तं च इति च अव्ययं भवति। तच्छीलादयः अर्थाः सम्बध्यन्ते, अपि च धात्वादयः अधिकारः सम्बध्यन्ते इति शेषः। अस्तु, व्याख्याता कथयति आत् ऋ गम हन जन येषां द्वन्द्वात् पञ्चमी समाहारद्वन्द्वः। कि किन अनयोः द्वन्द्वः, अत्र इतरेतरयोः द्वन्द्वः। किश्च किञ्च किकिनौ। लिट् चेति व्याचष्टे, तौ च लिडवदिति मूले द्रष्टव्यं, सूत्रार्थः द्रष्टव्यः। आदन्तात् हृदन्तात् गमादिभ्यश्च किकिनौ स्तः छन्दसि, नाम वेदे, तौ च लिडवत्, एवं खलु। लिड्वद्भावः अपि अत्र उच्यते इति। यदि वत्करणं मूले नास्ति, परन्तु किकिनौ लिट् भवतः इति अर्थः तत्र ग्राह्यः, लिट् वद् भवतः इति अर्थः तत्र ग्राह्यः। अस्तु, उदाहरणमस्ति पपिः सोमः। पाधातोः किः द्वित्वादिः, आल्लोपः, पापा कि, एवं खलु। नाम प्रकृते पापाने इति धातुः ग्राह्यः। लिड्वद्भावः कृतः, अतः लिड् धातुरभ्याससिद्धेन द्वित्वादिकं भवति इति भावः। अतः पापा कि आल्लोपः केन, तत्र आतोलोपे इति च पपु इ पपि, पपिः सोमम् इति। सोमं सोमपानशीलः, सोमपानस्वभावयुक्तः। सोमं पपिः नाम पिबति इति। यदि पिबति इति साक्षात् अर्थः न, ताच्छील्यार्थः अत्र अवश्यं द्रष्टव्यः। तच्छीलादयः अर्थः यत्र यः उक्तः। ऋदन्तस्य धातोः विषये उच्यते ददिरिति। आदन्तस्य एव इतोपि उच्यमानं वर्तते। व्याख्याता दाधातोः किः द्वित्वादि, ददिः, ददिः गाः, गवान् दाता इति भावः, दानशीलः इत्येव वस्तुतः। सम्यक्। इदानीं ऋदन्तस्य विषये उच्यते।
बभ्रिर्वज्रं व्याख्याता कृते बभ्रिर्वज्रम् इति भ्रियः किः दित्वादिः भृ कि भ्रुवृ कि अभ्यासस्य ऊर्धत्वं रपरत्वं हलादिशेषः जष्ट्वम् अभ्यासे चर्च इति बभ्र एवं बभ्र कि इत्यस्य इ अवशिष्यते यण् बभ्रि नाम ऋवर्णस्य स्थाने रेफः आगच्छति बभ्रि विभक्तिकार्ये बभ्रिः इति सिद्धं भवति बभ्रिर्वज्रं नाम वज्रस्य धारणशीलः इति भावः वज्रधारणशीलः इति अर्थः सम्यक् इदानीं गम् धातोः उदाहरणं प्रस्तौति जग्मिर्वा जग्मिर्युवा तत्र तदेव गम् कि किनः पक्षे अपि कि इत्येव अवशिष्यते एकः नित् अस्ति एकः नित् नास्ति तावदेव नित्करणस्य तु नित्यादिर्नित्यमित्यादि स्वरप्रयोजनम् अत्र भवेत् अस्तु तर्हि द्वित्वादिकं कृत्वा जग्म इ जग्मि विभक्तिकार्ये जग्मिः वा जग्मिः युवा गमनस्वभावशीलः ततः हन् धातोः उदाहरणं प्रदत्तं तत्र मूले जघ्निर्वृत्रम् अमित्रयम् एवं खलु जघ्निर्मित्रममित्रियम् इति वैदिकमेव उदाहरणं दत्तमस्ति इति भाति अत्र उदाहरणं तु जघ्निः इति साधनीयं व्याख्याता कथयति हनः किः द्वित्वादि गमहन् इति उपधः लोपः होहन्तेः इति कुत्वं हकारस्य घकारः भवति इति भावः अतः जघ्निः जघ्न इ जघ्नि विभक्तिकार्ये जघ्निः इति सिद्धं भवति सम्यक् ततः अग्रे अत्र साध्यते जज्ञिः इति जनधातुः अन्तिमः वर्तते खलु तर्हि जनेः किः द्वित्वादि तर्हि जन् इ एवं खलु तत्र जनधातोः कि एवं खलु द्वित्वं जन् इ तथा गमहनजनखनङ्गसां लोपः इत्यनेन उपधा लोपः जिन् इ श्चुत्वेन नकारस्य ञकारः जज्ञ इ जज्ञि विभक्तिकार्ये कृते जज्ञिः इति रूपमत्र सिद्धं भवति एवं खलु इदमपि सूत्रं छान्दसं परन्तु प्रकृते अग्रे वार्तिकमेकं पठ्यमानं वर्तते तत्र कि किन् अनयोः प्रत्ययोः अपेक्षा अस्ति इति कृत्वा नाम भाषायां नाम लोकेपि अपेक्षा अस्ति इति कृत्वा इदं सूत्रमत्र व्याख्यातं स्यात् इति चिन्तयामः इतः प्राक्तनः तु तत्र क्याच्छन्दसि इति प्राक्तनं सूत्रं तु वैदिकप्रक्रियायामेव व्याख्यातुम् उचितं भवति स्म यदि एषः भिन्नतया प्रकरणं कृतवान् एव अस्ति तर्हि अस्तु व्याख्याता कथयति जज्ञिः जनेः कियद् द्वित्वादि कथयति एवं किन्यपि बोध्यं स्वरे विशेषः अस्तु तत्तु पूर्वमेव उक्तं कथयति छान्दसमप्येतत् सूत्रद्वयम् ओहो अधुना कथयन्नस्ति व्याख्याता भाषायाम् इत्यादि वक्ष्यमाणवार्तिकविवेचनाय इह उपन्यस्तम् तर्हि प्रथमं सूत्रं यदस्ति तस्यापि वार्तिकेन सह सम्बन्धः अस्ति वा इति द्रष्टव्यं नाम क्याच्छन्दसि इत्यस्य सम्यक् अस्तु अग्रिमवार्तिकं पठित्वा विषयः स्फुटः अत्र भविष्यति वार्तिकं भवति भाषायाम् इति व्याख्याता इङ्गितं करोति मूले पश्यामश्चेत् तत्र वार्तिकं दृश्यते भाषायां धाय् कृसृगमिजनिनमिभ्यः इति वर्तते सम्यक् तत्र भाषायाम् इति
सप्तम्यन्तं पदं भवति। ततश्च धाय कृसृगमिजनिनमिभ्यः इति पञ्चम्यन्तं भवति। व्याख्याते वार्तिकमिदम् अग्रे कथयति धाय कृसृगमिजनि नमि रुधाय धारणपोषणयोः डुक्रियकरणे सृगतौ कम्लुगतौ जनिप्रादुर्भावे णमप्रह्वत्वे एते धातवः अत्र स्युः। कथयति एभ्यः षडभ्यः इति जातमस्ति तत्र डकारः डकारे हल् स्थापनीयः, अकारः नास्ति अत्र। डकारः हल् रूपः स्वीकर्तव्यः इति भावः। अस्तु, एभ्यः षड्भ्यः किकिनौ तौ च लिडवत् इति वक्तव्यमित्यर्थः। एवं खलु। तर्हि धातवः पुरतः वर्तन्ते, किकिनौ विहितौ विधीयमानौ स्तः, अतः एकमेकम् उदाहरणम् अत्र द्रष्टुं शक्यते। तत्र दधिः इत्यस्ति खलु, किकिनोः कृतयोः तत्र द्वित्वादि यथासम्भवं ज्ञेयम् इति भावः। धा धातोः किप्रत्यये दधिः धारणशीलः इति भावः। एवं खलु। दधि इति भिन्नार्थे, तत्तु नपुंसकलिङ्गे खाद्यविशेषः। ततः चक्रिः अग्रिमः धातुः अस्ति खलु, कृ धातुः द्वित्वं भवति, उरदत्वादिकं कृत्वा चक्र इयण चक्रिः। एवं खलु। अग्रिमः धातुः दृश्यते सृ मानव सृगतौ सृ कि सृ इ धातोः द्वित्वम् उरदत्वं रपरत्वं ससृ इ यण् सस्रि। एवं खलु। सरणशीलः इति भावः। विभक्तिकार्ये कृते सस्रिः इति रूपं सिद्धं भवति। जग्मिः इति रूपं पूर्वं साधितं वैदिकसूत्रे अपि लोके अपि भवति। गं धातोः द्वित्वादिकं कृत्वा जग्मिः इति सिद्ध्यति। जनि इति धातोः प्रक्रिया अपि पूर्वं चर्चिता अस्माभिः। जज्ञिः कथं द्वित्वादिकं भवति इत्यादिकं सर्वं। नेमिरिति व्याख्याता कथयति, मूले नेमिः इत्युक्तं खलु। कथयति नमेः किः द्वित्वं नम्नम् इ कथयति एत्वाभ्यासलोपौ केन अत एकहलमध्यनादेशादेर्लिटि नेम इ नेमिः इति नमनशीलः इति भावः। एवं खलु। इति अत्र रूपं भवति। अग्रे अत्र वार्तिकं वर्तते, व्याख्याता इङ्गितं करोति सा सहीति मूले द्रष्टव्यम्। तत्र वार्तिकमस्ति सा सहि वावहि चाचलि पापतीनाम् उपसङ्ख्यानम्। सा सहि वावहि चाचलि पापतीनाम् इति षष्ठी बहुवचनान्तं भवति। उपसङ्ख्यानम् इति प्रथमान्तं भवति। सा सहिश्च वावहिश्च चाचलिश्च पापतिश्च। सा सहि वावहि चाचलि पापतयः तेषां सा सहि वावहि चाचलयः एवं तेषां सा सहि वावहि चाचलि पापतीनाम् इति। सा सहि वावहि चाचलि पापति इति चत्वारः विषयाः अत्र उक्ताः वर्तन्ते। कथयति व्याख्याता कथयति सहेर्यङि द्वित्वादौ दीर्घोकितः इति दीर्घे सम्यक् नाम सा सहि इति शब्दविषये आदौ व्याख्याता अत्र कथयन्नस्ति। अस्तु, इतः वयम् अग्रे पठिष्यामः। अत्र किं किं निपातितमस्ति इत्यादिकं सर्वं व्याख्यात्रा वक्ष्यते, वयम् अग्रे द्रक्ष्यामः। ततः अस्य वार्तिकस्य अर्थः यः मूले उक्तः वर्तते सोऽपि अस्माभिः द्रक्ष्यते। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्ये महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां
पूर्वार्धे कथितास्तुर्ये पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एष 35 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।